विश्वमानुषक साह्यामदा समार्यन्त्वयायुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदा मन्यु विशा ईणते मानुषीर्या पाहि नो मन्यो तपसा सजोषा अभी मन्यो तवसस्तवीयान् तपसा युजा विजहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वा वसून्या भरात्पन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयं भूर्भामो अभिमातिषाः विश्वचर्षणिः सहुरिस्सह वानस्मास्वो जः पृतनासुधेः अभागः सन्नपपरेतो अस्मितवक्रत्वादविषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जिहीणाहं स्वातनोर्बलदेयायमेः अयन्ते अस्म्युपमे ह्यर्वाङ्क्रतीचीनः सहुरे विश्वधायः मन्यो वज्रिन्नभिमामावृत्स्वहना वदस्यो ऋतवोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घनावभूरि जुहोमि ते धरुणं मध्वो अग्रमुभा उपांशु प्रथमापि भाव त्वया मन्यो सरथमारुजन्तो हर्षमाणासो दृषितामरुत्वः तिग्मेषव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरिव मन्योत्विषितः सहस्वसेनानीर्नः सहुरे हूतये हत्वाय शत्रून् विभजस्व वेदवोजो मिमानो विमृधो नुदस्व सहस्वमन्यो अभिमातिमस्मे मृजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुद्रे वशीवशन्नयस एकचत्वम् एको बहूनामसि मन्यवीळितो विषो विषंयुधये संशिशाधि अकृत्तरुक्त्वया युजा वयन्द्युमन्तं घोषो विजयाय कृण्महे विजेषकृदिन्द्र इवानवब्रभोस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयतः बभूथ आभूत्या सहजा वज्रसायकसहो बिभर्ष्यभिभूत उत्तरम् क्रत्वा नो मन्यो सह मेद्येति महाधनस्य पुरुहूत संसृजे संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्यो भियं दधानाहृ
हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम्। ॐ शान्तिः शान्तिः शान्तिः।